साईत्रयाय विद्महे संजय बाबाय धीमहि तन्नः सर्वः प्रचोदयात्। ॐ साईत्रयाय विद्महे संजय बाबाय धीमहि तन्नः सर्वः प्रचोदयात्। ॐ साईत्रयाय विद्महे संजय बाबाय धीमहि तन्नः सर्वः प्रचोदयात्। ॐ शांति शांति शांति। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ शांति शांति शांति। Charan पर स्वामी त्वं चरणं मम। गुरु ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। हरि ओम। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। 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 ॐ। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ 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 शान्ति शान्ति। शान्तिः। सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु। ॐ शान्ति शान्ति शान्तिः। समस्तजीवा सुखिनो भवन्तु। समस्तजीवा सुखिनो भवन्तु। समस्तजीवा सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः। जय बोलो भगवान श्री संजय साई बाबा जी की जय। जय बोलो भगवान श्री संजय साई बाबा जी की जय। जय बोलो भगवान श्री संजय साई बाबा जी की। चरण स्पर्श भगवान बाबा तुम शरणम मम। धन्यवाद।